जय कामाक्षीदेवी। लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्थरहसिते साता मध्ये च वाङ्मनोतीता सीतालोचनपाते स्फीताकुचसीम्नि शाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतिं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटिं पुण्या कापि पुरन्द्री पुङ्कितकन्दर्पसम्पदा वपुषा पुलनिचरीकम्पायाः पुरमथनं पुलकणिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेकं तटसीमणिकम्पायाः तरुणिमसर्वस्वमाद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पसरं सविधसीम्निकम्पायाः आद्रक्षमत्तयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलेः संसृतकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविसिकं स्वाधिमसमुदाय सारकोदण्डम् आदृतकाञ्चीकेळनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दुकुहरमधुधाराम् उन्नम्रस्तनकलसीम् उत्सवलहरीमुपास्महे शम्भोः येन सुदीर्घलोचनं येन परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितम् एवं पदधूरमेकमवलम्बे स्वयमानमुखं काञ्ची अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुर्वयमानन्दामृतौ बुधौ मग्नाः कुतुकजुषि काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते जनो मनोऽयं कुलगिरिपरिबृढकुलैकमणिदीपे మూక పంచశతి ఆర్య శతకం 19 నుంచి 30 శ్లోకాలు. ఓం శ్రీ